ओम मुनित्रयं नमस्कृत्य उक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं पुनः स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र हलन्तपुल्लिङ्गप्रकरणे भवामः। प्रकरणस्यास्य अस्माकं क्रमे तत्र 38तमः पाठः गतपाठः प्रवृत्तः। अस्मिन् 38 पाठे सर्वादौ वयं स्कोः संयोगाद्योरन्ते च इत्यस्य सूत्रस्य विगतपाठे यः अर्थः दृष्टः तस्य अर्थस्य विनियोगं भृस्ज इति शब्दे कृतवन्तः। तत्र संयोगादेः सकारस्य लोपं वयं कृतवन्तः। ततश्च तत्र भृज इति शब्दः मूलतः लब्धः। तत्र वस्तुतः सुप्रत्यये परतः इदं सम्पन्नम्, अतः मूलशब्दः तु भृस्ज इत्येव। सोर्लोपे सति जष्ट्वचर्त्वादिकञ्च विधाय भृट् भृड् इति रूपद्वयं तत्र लब्धम्। ततः द्विवचनादौ सस्यश्चुत्वेन शः, तस्य जष्ट्वेन जः इति तत्र मूले एव उक्तं। भृज्जौ भृज्जः इत्यादीनि अन्यानि अपि रूपाणि तत्र सर्वाणि अपि अस्माभिः साधितानि। ततः अनन्तरं तत्र सूत्रम् अस्माभिः यत्पूर्वं पठितमासीत् ऋत्विगददृक्, तस्य सूत्रस्य प्रथमः एव शब्दः यः पठितः ऋत्विक् इति, तस्य उदाहरणम् अत्र दृष्टं ऋत्विक ऋत्विग इति। तत्र मूले उक्तं यत् ऋत्विकददृक् इत्यादिना ऋतौ उपपदे यजेः क्विन्, नाम ऋतु इति उपपदे सति यजधातोः क्विन् इति प्रत्ययो भवति इति। ततः क्विन्नन्तत्वात् कुत्वम् इति अपि तत्र पठितं। कुत्वानन्तरं वैकल्पिकचत्वात् रूपद्वयम् अस्माभिः लब्धं, ऋत्विक ऋत्विग् इति। अन्यानि अपि रूपाणि अत्र अस्माभिः ऋत्विजौ ऋत्विजः इत्यादीनि साधितानि। ततः ऊर्जबलप्राणनयोः इत्यस्मात् क्विपि सति ऊर्ज इति जकारान्तः शब्दः यः साधितः, तत्र रात्सस्य इति नियमः स्मारितः ग्रन्थकारेण। रात्सस्य इति नियमात् न संयोगादिलोपः, नाम संयोगान्तस्य लोपः इत्यनेन ककारस्य लोपः न भवति। रेफात् परतः संयोगान्तवर्णस्य लोपः चेत् तर्हि सकारस्य एव नान्यस्य इति नियमः अस्माभिः पूर्वं तत्र यः पठितः तद्विषये तस्य स्मारणम् अत्र ग्रन्थकारेण कारितम्। ऊर्क ऊर्ग ऊर्जौ ऊर्जः इत्यादीनि च तत्र रूपाणि अस्माभिः साधितानि। ततः तत्र एवं रीत्या जकारान्तः शब्दः उपसंहृतः, दकारान्तेषु च अस्माभिः प्रविष्टं। तत्र च दकारान्तेषु कतिपये नैव सर्वनामशब्देषु कतिपये दकारान्ताः शब्दाः ये, तान् शब्दान् आदाय तत्र कथनम् आरब्धम् अथवा तेषां निरूपणम् आरब्धं वर्तते ग्रन्थकारेण। तत्र सर्वनामशब्देषु हलन्तेषु त्यद् शब्दः अस्माभिः प्रथमतया स्वीकृतः, स एव च सर्वनामशब्देषु प्रथमतया दृश्यते अपि। विशेषेण सर्वादिगणे तत्र अवान्तरगणः यः त्यदादिगणः तस्य तत्र दर्शनं भवति। तत्र मूले उक्तं त्यदाद्यत्वं पररूपत्वं च, अर्थात
त्यद् सु इत्यवस्थायां त्यद् इत्यत्र दकारस्य अकारादेशः पररूपत्वञ्च अर्थात् त्या अ अनयोः पररूपत्वात् त्य इति लभ्यते। त्या स् इत्यवस्थायां तत्र त्य इत्यत्र यः तकारः वर्तते तस्य सकारविधानार्थं तत्र अस्माभिः अग्रे सूत्रं पठितं। तदोस्सावनन्त्ययोः इति तस्य अर्थः दृष्टः। त्यदादीनां तकारदकारयोः अनन्त्ययोः सः स्यात् सौ परे। सुप्रत्यये परतः एव इदं सूत्रं कार्यं करोति। अस्माकं सुप्रत्ययः परतः अस्त्येव, अतः तत्र त्यदादिगणस्थः यः त्यद् इति शब्दः वर्तते तस्य तकारस्य सकारादेशः कृतः स्यः इति प्रथमाविभक्तेः एकवचने रूपं साधितम्। ततः तत्र गतपाठस्य अन्ते व्याख्यायाः याः पङ्क्तयः अस्माभिः पठिताः ताः एकवारं पुनः स्मरामः। तत्र उक्तं तकारदकारयोरिति सूत्रे तश्च दच इति विग्रहः तकारात् अकारः उच्चारणार्थः इति भावः सः स्यादिति आदेशेऽपि अकारः उच्चारणार्थः इति एवं रीत्या व्याख्यायाः भागः गतपाठस्य अन्ते अस्माभिः लक्षितः स्पृष्टः। इतः अग्रे अस्माभिः पठनीयं वर्तते। एवञ्च अयम् आसीत् अस्माकं क्रमे हलन्तपुल्लिङ्गप्रकरणस्य 38 पाठः। अधुना तावत् अस्माकं क्रमे हलन्तपुल्लिङ्गप्रकरणस्यास्य 39 पाठः अथवा 39 पाठः आरब्धो भवति। तत्र 39 पाठस्य आरम्भे अत्र वयं तदेव त्यद् शब्दस्य द्विवचनस्य नाम प्रथमविभक्तेः द्विवचनस्य रूपम् अग्रे पश्यन्तः स्मः। क्रमशः अन्यानि अपि रूपाणि अत्र अस्माभिः साधयिष्यन्ते वक्ष्यन्ते। तत्र कथयति त्यौ इति मूले उक्तं त्यौ इति कथयति सौ इत्युक्तेर्नसत्वम् इति भावः। नाम प्रकृते तत्र नाम त्य एतावत् नाम विभक्तौ परतः त्यदादिनामः पररूपम् इत्येतत् कार्यद्वयं विधाय त्य इति तु सर्वत्र समानं वर्तते। परन्तु प्रकृते तकारस्य सकारादेशः न भवति। कुतः न भवति? यतोहि तत्र यः विधायकः वर्तते नाम येन अत्र विधानं क्रियते सूत्रेण तस्मै परतः सुप्रत्ययः अपेक्षितः भवति। नाम अस्मै सूत्राय सुप्रत्ययः परतः नास्ति। अत्र तु औ इति प्रत्ययः परतः वर्तते। औ इति प्रत्ययः परतः वर्तते तर्हि तु तकारस्य सत्वं न भविष्यति। अतः त्या औ इत्यवस्थायां वृद्धिरेव भवति। त्यौ इति रूपं तत्र सिद्धं भवति। समीचीनं। बहुवचने त्ये त्य इति तथैव अस्ति। जस् आगच्छति। कथयति सर्वनामत्वात् जसषि इति भावः। पूर्वम् अस्माभिः तत्र सर्वशब्दविषये पठितम् अस्ति। तत्र बहुवचने जस इति या विभक्तिः भवति तस्याः स्थाने षि इति आदेशो भवति। प्रकृते अपि अदन्तत्वं लब्धं वर्तते त्यदादिनामः इति विधानानन्तरम्। अतः जस् यः वर्तते तस्य स्थाने षि इति आदेशः भवत्येव।
अतः त्या ई गुणः त्ये इति प्रथमाविभक्तेः बहुवचने रूपं सिद्धं भवति। द्वितीया एकवचने तु त्यम् अं भवति पूर्वरूपं, मूले रूपं प्रदत्तमेव वर्तते। द्विवचने रूपे परिवर्तनं नास्ति, त्यान् इति रूपं भवति। नैव द्विवचने त्यौ इति सत्यं, तत्र भेदो नास्ति। बहुवचने तु सर्वान् इति वत् त्यान् इति भवति। त्यदादिनामः अतो गुणे इति यथा पूर्वम् अत्रापि भविष्यति। सम्यक्। ततः तत्र तृतीया विभक्तेः एकवचने त्येन, द्विवचने त्याभ्यां, बहुवचने त्यैः, चतुर्थ्यां त्यस्मै। तत्र व्याख्याता कथयति स्मायादीनाम् उपलक्षणमिदं मूले तु नोक्तम्, नाम तत्रैव सर्वनामत्वात् जसः शीभावः, जसः शीभावः इति भावः, क्व प्रयोगः दर्शितः खलु त्ये इति। नाम त्ये इत्यनेन सर्वनामसम्बद्धं कार्यमत्र प्रदर्शितम्, इङ्गितेन तस्य अत्र प्रदर्शनं कृतं। तस्य इदम् उपलक्षणं भवति। नाम अन्यत्रापि अत्र सर्वनामगणं निमित्तीकृत्य यानि यानि कार्याणि प्राप्नुवन्ति तानि सर्वाणि अत्र यथावत् बोध्यानि इति भावः। अग्रे त्यं त्यौ त्यान् त्येन त्याभ्यां त्यैः त्यस्मै त्याभ्यां त्येभ्यः। व्याख्यात्रा अस्मत्सौकर्यार्थं सर्वाणि रूपाणि अत्र उपस्थाप्यमानानि वर्तन्ते। पञ्चम्याः रूपं ददाति त्यस्मात्, द्विवचने त्याभ्यां त्येभ्यः। षष्ठ्यां वदति अग्रे त्यस्य त्ययोः त्येषां। सप्तम्यां त्यस्मिन् त्येषु। एवं खलु। अग्रे कथयति एवं तद् शब्दः, मूले पश्यन्तु, सः तौ ते इति इमानि रूपाणि तद् शब्दस्य वर्तन्ते। यतोहि तद् शब्दः अपि त्यदादिषु पठितः वर्तते। तत्रापि सर्वा प्रक्रिया त्यद् शब्दवदेव। त्यद् सु त्यदादिनामः, तद् सु त्यदादिनामः, त सु अतो गुणे पररूपं त सु तदोस्ससावनन्त्ययोः, तकारस्य सकारः स स्, सस्य ऋत्वे विसर्गे सति सः इति रूपं सिद्धं भवति। अतः अस्यापि रूपाणि सः तौ ते, तं तौ तां, तेन ताभ्यां तैः, तस्मै ताभ्यां तेभ्यः, तस्मात् ताभ्यां तेभ्यः, तस्य तयोः तेषु, क्षन्तव्यः, तेषां। सप्तम्यां तस्मिन् तयोः तेषु इति इमानि रूपाणि अन्यानि अपि तद् शब्दस्य ज्ञेयानि। सम्यक्। ततः अग्रे कथयति परमस इति, मूले पश्यन्तु, परमसः, परमतौ, परमते। कथयति अत्वादीनाम् आङ्गत्वात् तदन्तेऽपि प्रवृत्तिः इति भावः। नाम तत्र त्यदादीनामः तदोस्ससावनन्त्ययोः इति च एते ये विधयः वर्तन्ते, अत्वादयः, अत्वं नाम त्यदादिनामः इति भावः। अङ्गाधिकारे पठिताः वर्तन्ते ते विधयः इति कृत्वा तदन्तेऽपि प्रवृत्तिः भवति। नाम परमश्चासौ सः च एवं विग्रहः क्रियते तर्हि तत्र परम इति पूर्वपदत्वे सति तद् इति उत्तरपदत्वे च सति परमतद् इति समस्तपदादपि सुप्रत्यये परतः त्यदादीनामः इति अपि च पररूपत्वम् अतो गुणे इत्यनेन पररूपत्वं च इत्येतत् कार्यद्वयम् अपि तत्र भवत्येव। एवं खलु। अतः प्रकृते तदेव
परमसः परमतौ परमते, परमतं परमतौ परमतान्। तृतीय परमतेन परमताभ्यां परमतैः परमतस्मै परमताभ्यां परमतेभ्यः। चतुर्थी परमतस्मै परमताभ्यां परमतेभ्यः, चतुर्थी उक्ता किल। पञ्चमी परमतस्मात् परमताभ्यां परमतेभ्यः, परमतस्य परमतयोः परमतेषां परमतस्मिन् परमतयोः परमतेषु इत्येवं तत्र अन्यानि रूपाणि अपि तत्र अवगन्तव्यानि। अग्रे कथयति, ननु युष्मच्छब्दस्यापि त्यदादित्वात् तस्यापि प्रथमैकवचने त्वम् इत्यत्र तदोस्ससावनन्त्ययोः इति सत्वं कुतो न स्यात्। एवं खलु। इदानीमत्र कश्चन विचारः वर्तते। यद्यपि युष्मद्शब्दः अग्रे पठिष्यते, युष्मद्शब्दविषये विमर्शः अग्रे करिष्यते, परन्तु प्रकृते केचन विचाराः प्रकृते वर्तन्ते, ते आदौ श्रोतव्याः। पश्यन्तु, युष्मत्शब्दः वर्तते खलु, त्यदादिगणे पठितः वर्तते। त्यदादित्वात् तस्यापि प्रथमैकवचने त्वम् इत्यत्र, नाम त्वम् इति प्रयोगः भवति। कथयति, तदोस्ससावनन्त्ययोः इति सत्वं कुतो न स्यात्। तर्हि त्वम् इति निष्पन्नं रूपं वर्तते, यत् त्वम् इति कथं निष्पद्यते इति तु अग्रे पठिष्यते, परन्तु मूलशब्दः तु तत्र युष्मद् वर्तते, स च त्यदादिनामः, स च त्यदादिष्वेव अन्तर्भवति। एवं खलु। तस्माच्च सुप्रत्ययः परतः भवति वा न वा। अतः तस्यापि सत्वं कुतो न स्यात्, नाम तत्र त्वम् इत्यस्य स्थाने सकारादेशे सति, केन तदोस्ससावनन्त्ययोः इत्यनेन सत्वे सति स्वम् इति खलु प्रयोक्तव्यं। कथं त्वम् इति प्रयुज्यते इत्यत आह, नाम तत्र समाधानं कथयति। भोः तथा न भवति। अत्र भवता स्वयं तत्र भवतापि तत्र सिद्धान्तः पठितः वर्तते, स्मरतु तं सिद्धान्तं। सः कः सिद्धान्तः इति चेत् पश्यतु, इत्यत आह, किमाह पश्यन्तु, द्विपर्यन्तेति। मूले उक्तं खलु, द्विपर्यन्तानाम् इत्येव। कथयति, त्यदादिनामः इत्यत्र पठितं द्विपर्यन्तानामेवेष्यते इति वार्तिकं। तदोस्ससावनन्त्ययोः इत्यत्राप्यनुवर्तते एव इत्यर्थः। एवं खलु, नाम तस्य अनुवर्तनमत्रापि भवत्येव। तच्च अस्माभिः वार्तिकं त्यदादिनामः इत्यत्र पठितं। द्विपर्यन्तानामेवेष्टिः, नाम भाष्यकारस्य सा इष्टिः वर्तते, भाष्यकारेण तथा इष्यते। कुतः? अपेक्षितप्रयोगाणाम् अन्वाख्याननिमित्तं। कथयति, ततः किमित्यताः, नाम तेन किं, नेहेति। मूले पश्यन्तु, नेह त्वम्, अर्थात् युष्मच्छब्दस्य यः तकारः लब्धः भवति, त्वाहौसौ इति एकं सूत्रमग्रे पठिष्यते। एवं खलु, तस्य तकारस्य सुप्रत्यये परतः त्यदादिनां तदोस्ससावनन्त्ययोः इत्यनेन सूत्रेण तत्र सत्वं वक्तुं न शक्यते, अन्यथा स्वम् इति अनिष्टं रूपं भवति। अपेक्षितं तु रूपं त्वम् इत्येव। कथयति, इह शब्दविवक्षितमाह, नाम तेनेह न, तेन इह न, नेह नाम न इह, नाम इह नाम क्व, त्वम् इत्यत्र इति भावः। कथयति, युष्मच्छब्दस्य द्विपर्यात्
उपर्येव सर्वादिगणपाठात् इति भावः। नाम युष्मच्छब्दः यः वर्तते सः तु त्यदशब्दादारभ्य द्विशब्दं यावत् ये शब्दाः पठिताः तेषु नान्तर्भवति खलु, तेषु युष्मच्छब्दः नान्तर्भवति खलु। तस्मात् उपरि एव, नाम तस्मात् अग्रे एव युष्मच्छब्दस्य पाठो वर्तते इति भावः। सम्यक्। अग्रे कथयति, ननु त्वाहौ सौ इति तकारोच्चारणसामर्थ्यादेव, त्वाहौ सौ इति सूत्रकारणादेव खलु युष्मद् इत्यत्र त्व इति आदेशः श्रूयते। मपर्यन्तस्य त्व इति आदेशः क्रियते, तेन अचिरेण पठिष्यते तत्सूत्रमपि अग्रे। कथयति, इति तकारोच्चारणसामर्थ्यादेव त्वम् इत्यत्र सत्त्वं न भवति। त्वम् इति यद्वर्तते तत्र सकारादेशः न भवति। नाम पुनः पूर्वपक्षः अस्ति अत्र, एकं समाधानं प्राप्तं, तत्र आक्षेपः वर्तते, पुनः तस्य समाधानं करिष्यते। एवं खलु कथितं, त्वम् इत्यत्र सत्त्वं न भवति। कुतः? त्वाहौ सौ इति तकारोच्चारणसामर्थ्यादेव, नाम त्व इति आदेशः यः क्रियते म पर्यन्तस्य। अन्यथा कथयति, अन्यथा स्वाहौ सौ इत्येव ब्रूयात् वा न वा? स्वाहौ सौ इत्येव खलु कथयति स्म, यदि सत्त्वमेव अपेक्षितं भवति स्म, परन्तु त्वाहौ सौ इति त्व इति उक्तं, तेन उच्चारणसामर्थ्यादेव अत्र तकारस्य सकारः न भवति। तेन किं? तेन इति चेत् कथयति, अतः द्विपर्यन्तानाम् इति अनुवृत्तिः इह व्यर्था, न द्विपर्यन्तानामेवेह इष्यते इति एतस्य वार्तिकस्य अनुवर्तनं प्रकृते तदोस्सस्सावनन्त्ययोः इत्यत्र व्यर्थम्। त्वम् इत्यत्र खलु भवता सत्त्वं रक्षणीयं, नाम सकारादेशविधानं त्वम् इत्यत्र रक्षणीयं खलु। तत्र त्व येन सूत्रेण आगच्छति, त्वाहौ सौ त्व इति आदेशः क्रियते, युष्मद् इत्यत्र युष्म इति म पर्यन्तस्य भागस्य त्व इति आदेशः क्रियते, तत्र तकारोच्चारणसामर्थ्यादेव सत्त्वं न भविष्यति। अन्यथा सत्त्वमेव अपेक्षितं स्यात् यदि, तर्हि स्वाहौ सौ इति खलु उच्चारयति स्म, परन्तु तथा न कृतवान् सः, वा न वा? अतः तत्र एषा अनुवृत्तिः व्यर्था इत्याशङ्क्य निराकरोति। न न न न न न, व्यर्था नास्ति, अपेक्षिता एव अस्ति। कुतः अपेक्षिता? तद् तस्य निराकरणं करोति, तदेव न चेति कथयति, तमेव पक्षं, न च इति, न च तकारोच्चारणसामर्थ्यान्नेति वाच्यं। नाम त्वाहौ सौ इत्यत्र तकारोच्चारणसामर्थ्यादेव प्रकृते सत्त्वं न भविष्यति इति न वक्तव्यम् इति भावः। तदेव अग्रे कथयति, तकारोच्चारणसामर्थ्यादिः सत्त्वं न इति न वाच्यम् इत्यन्वयः। नाम एवं रीत्या पङ्क्तेः भवन्तः अर्थम् अस्याः जानन्तु इति कथयति। द्विपर्यन्तानाम् इति अननुवृत्तौ त्वम् इत्यत्रापि सत्त्वं स्यात्, एवं खलु। द्विपर्यन्तानामेवेष्यते इत्यस्य अनुवृत्तिः यदि अत्र न स्यात्, तर्हि त्वम् इत्यत्रापि नूनमेव सत्त्वं स्यात्। तर्हि अधुनैव यदुक्तं यद् उच्चारणसामर्थ्यं, तर्हि तत्र तकारस्य उच्चारणस्य प्रयोजनं किं? तत्तु तर्हि अनर्थं स्यात्। भवता उच्चारणसामर्थ्यात् अत्र तकारस्य सकारः न भवति इति नाङ्गीक्रियते, द्विपर्यन्तानाम् इति अस्य अनुवर्तनं तदोस्ससावनन्त्ययोः इत्यत्रापि आनीयते। तर्हि त्वाहौ सौ इत्यत्र तकारोच्चारणं यद् कृतं तस्य किं प्रयोजनं? किमर्थं तत्र तकारोच्चारणं पठितवान्? तदेव अग्रे पृच्छति, न च त्वाहौ सौ इति तकारोच्चारणानर्थक्यं। तत्र पठितस्य तकारस्य उच्चारणस्य अनर्थक्यं नास्ति, एवं खलु। कुतः? कथयति,
त्वाम् अतिक्रान्तः अतित्वं मूले पश्यन्तु अतित्वम् इति गौणे चरितार्थत्वात् मूले उक्तं खलु तस्यैव अर्थं कथयन् अस्ति व्याख्यायां त्वाम् अतिक्रान्तः अतित्वम् इति प्रयोगः इति गौणे युष्मच्छब्दस्य त्वादेशे एवं खलु अतियुष्मद् सु तस्य स्थाने अं भवति युष्मद् इति मपर्यन्तस्य स्थाने त्व इति आदेशः भवति अति त्व अम् अति त्व अद् अम् अतित्वं तत्र अद् इत्यस्यापि लोपः भवति तद् अग्रे पठिष्यते अतित्वं कथयति गौणे युष्मत् शब्दस्य त्वादेशे नाम अत्र त्वाम् अतिक्रान्तः अतित्वम् इत्यत्र युष्मत् शब्दः गौणः वर्तते त्वाम् अतिक्रान्तः तु अन्यः कश्चन वर्तते देवदत्तः वा यज्ञदत्तः वा कश्चन कथयति युष्मत् शब्दस्य त्वादेशे त्वाहौ इति तकारोच्चारणस्य लब्धप्रयोजनत्वादित्यर्थः अर्थात् युष्मत् शब्दः यदा गौणत्वं भजते तदा अपि तस्य सकारस्य तकारः न भवतु क्षन्तव्यः तदापि तस्य तकारस्य सकारः न भवतु सः तकारः तकाररूपेण सः तत्र तकाररूपेण एव श्रूयेत एवं खलु तदर्थं तत्र त्वाहौसौ इत्यत्र तकारग्रहणस्य चारितार्थ्यं वर्तते तत्र तकारग्रहणम् एतदर्थमेव कृतं वर्तते यत् अतितद् नैव अतित्वम् इत्यत्रापि तकारस्य श्रवणं भवत्वेव इति सम्यक् इदमेव च मूले तत्र उक्तं पश्यन्तु अतित्वं गौणे चरितार्थत्वात् नाम तकारोच्चारणं यत् कृतं वर्तते तस्य गौणे अपि तकारत्वेन एव श्रवणं भवतु एतदर्थं त्वाहौसौ इत्यत्र स्वाहौसौ इति न उक्तं त्वाहौसौ इत्यत्र तकारस्य एव उच्चारणं कृतम् इति भावः समीचीनम् अग्रे कथयति न च इदानीं पुनः अग्रे कश्चन विचारः वर्तते नाम एतत् सम्बद्धः एव परन्तु शृङ्खला एका एव वर्तते विचारशृङ्खला कथयति न च अतित्वम् इत्यत्रापि सत्त्वप्रवृत्तेर्दुर्वारत्वात् त्वाहौ इति तकारोच्चारणानर्थक्यं दुर्वारमिति वाच्यं नाम अतित्वम् इति यद् वर्तते तत्रापि सत्त्वस्य प्रवृत्तिः या वर्तते सत्त्वप्रवृत्तिः नाम का तदोस्ससावनन्त्ययोः अतः तस्य निवारणाय द्विपर्यन्तानामेवेष्टि इति कर्तव्यमेव नाम तत्रापि सत्त्वं भविष्यत्येव दुर्वारत्वात् नाम वारयितुं दुःशकम् अर्थात् वारयितुं न शक्यते किं सत्त्वं क्व अतित्वम् इत्यत्रापि कथयति दुर्वारत्वात् त्वाहौसौ इति तकारोच्चारणानर्थक्यं दुर्वारं नाम तकारस्य उच्चारणस्य यत् आनर्थक्यं वर्तते तदपि वारयितुं न शक्यते अर्थात् त्वाहौसौ इत्यत्र कथञ्चित् तकारोच्चारणम् अनर्थकमेव इति वाच्यम् इति न वक्तव्यं कुतः कथयति सत्त्वस्य सर्वाद्यन्तरगणकार्यत्वेन गौणे तस्य अप्रवृत्तेः इति नाम सत्त्वं यद् वर्तते तस्य सत्त्वस्य सर्वाद्यन्तरगणकार्यत्वेन नाम सर्वादिगणे अन्तर्गणः यः वर्तते तद् अन्तर्गणम् आदाय खलु सत्त्वं प्रवर्तते केन तदोस्ससावनन्त्ययोः इत्यनेन सर्वाद्यन्तरगणकार्यत्वेन गौणे तस्य प्रवृत्तेः नाम गौणे तस्य प्रवृत्तिः न भवति कस्य सत्त्वस्य तदोस्ससावनन्त्ययोः इत्यस्य अत एव आह नाम अतः तत्र कथयति किं कथयति संज्ञायाम् इति
नाम एतावता तर्हि किं प्रवृत्तम्? एतावता प्रवृत्तमिदं यत् गौणत्वे अपि तत्र अस्य प्रवृत्तिः न भवति। कस्य? सत्त्वस्य। अतः तदर्थं द्विपर्यन्तानामेव वेष्टिः इति तत्र स्वीकर्तव्यमिति नास्ति इत्येव खलु आयातम् एतावता। पुनः पश्यन्तु, न च अतित्वम् इत्यत्रापि सत्त्वप्रवृत्तेर्दुर्वारत्वात्, नाम सत्त्वं वारयितुं न शक्यते। त्वाहौसौ इति तकारोच्चारणानर्थक्यं दुर्वारमिति वाच्यं, नाम तकारस्य उच्चारणस्य अनर्थक्यं वारयितुं शक्यते इति न वक्तव्यं। नाम तथा न भवति, तकारोच्चारणमत्र अपेक्षितमेव वर्तते। कथयति? सत्त्वस्य सर्वाद्यन्तरगणकार्यत्वेन गौणे तस्य अप्रवृत्तेः। एवं खलु? नाम सर्वाद्यन्तरगणकार्यत्वेन गौणे तस्य प्रवृत्तिः न भवति इति। तर्हि गौणे यदि प्रवृत्तिः न भवति तर्हि अतित्वम् इत्यत्र गौणे कथं प्रवृत्तिः दर्शिता? न च तकारोच्चारणसामर्थ्यान्नेति वाच्यम् इत्युक्तं खलु। तथा अतित्वम् इति गौणे चरितार्थत्वात्। गौणे तकारः अपेक्षितः। कुतः अपेक्षितः? प्राप्नोति। केन प्राप्नोति? तदोस्ससावनन्त्ययोः इत्यनेन प्राप्नोति। तत्रापि तकारस्य सकारः एव भवतु एतदर्थम्। एवं खलु? तर्हि तत्र अस्मिन्नेव सन्दर्भे उच्यमानं वर्तते, नाम एवं न वक्तव्यम्। अतित्वम् इत्यत्र सत्त्वप्रवृत्तेर्दुर्वारत्वात् तौहौसौ इति तकारोच्चारणानर्थक्यं दुर्वारम् इति न च वाच्यम् इति एवम् अन्वयः। सत्त्वं यद् वर्तते तस्य सर्वाद्यन्तरगणकार्यत्वेन गौणे तस्य अप्रवृत्तेः। सत्त्वस्य तस्य अप्रवृत्तेः इत्येवम् अत्र अन्वयः ज्ञातव्यः। सत्त्वस्य सर्वाद्यन्तरकार्यत्वात् गौणे तस्य अप्रवृत्तिः। तस्य अप्रवृत्तिः नाम कस्य? सत्त्वस्य वा अथवा त्वाहौसौ इति त्वादेशस्य वा? सत्त्वस्य एव। अस्तु, पश्यामः किं कथयन् अस्ति अग्रे। अपेक्षायां सत्यां मूलमादाय पुनः समन्वयनं करिष्यामः। कथयति? अत एव आह संज्ञायामिति। मूले पश्यन्तु, संज्ञायां गौणत्वे च असत्त्वेन, संज्ञायां गौणत्वे च अत्वसत्त्वेन, सत्त्वेन अत्वसत्त्वेन, नाम संज्ञायां गौणत्वे च अत्वं न भवति, सत्त्वमपि न भवति। कुतः? पठितं खलु पूर्वं। संज्ञोपसर्जनीभूतास्तु न सर्वादयः। कथयति? त्यदिति कस्यचित् नाम इदं। त्यदिति कस्यचित् नाम वर्तते। अतः प्रकृते तकारस्य सकारः न भवति। तदोस्ससावनन्त्ययोः इत्यनेन अतित्यद्। अतः न, तत्र मूले रूपत्रयं दत्तं खलु। त्यद् त्यदौ त्यदः। विद्यमानस्य तकारस्य सकारः न भवति। कुतः? संज्ञा वर्तते। द्विवचने बहुवचने तु सत्त्वस्य प्राप्तिरेव न भवति। एवं खलु? अग्रे कथयति? अतित्यदिति। मूले उक्तं खलु। अतित्यद् अतित्यदौ अतित्यदः। त्यम् अतिक्रान्तः इति विग्रहः। एवं खलु? तर्हि तत् अत्रापि गौणत्वं वर्तते। तर्हि गौणत्वादेव तत्र सत्त्वं न प्रवर्तते। कुतः? संज्ञोपसर्जनीभूतास्तु न सर्वादयः इति। तथा चेत् यथा गौणत्वेन अत्र अतित्यदित्यादिषु वारितं, तद्वत् गौणत्वेन अतित्वम् इत्यत्रापि सत्त्वं वार्येत किल? वा न वा? वा न वा? अतित्यद् इत्यत्र यथा गौणत्वं वर्तते, तद्वत् अतित्वम् इत्यत्रापि गौणत्वमस्ति एव खलु? परन्तु
आं सत्यं, यथा अतित्यद इत्यत्र गौणत्वात् सत्त्वं न भवति, तद्वत् अतित्वम् इत्यत्रापि गौणत्वात् सत्त्वं न भवति खलु, वा न वा? आं, गौणत्वेन स्यात् सत्त्वं, परन्तु प्रधाने तु स्यात् खलु। प्रधानः कः? त्वं। त्वं तु प्राधान्यमेव भजते, तत्र न स्यात् इति एतत् कृत्वा तत्र द्विपर्यन्तानामेव वेष्टिः इत्यस्य अनुवर्तनं स्वीकर्तव्यमेव। मूले एव अवधानं कुर्वन्तु। इदानीं व्याख्यायामपि सम्यगेव उक्तमस्ति, परन्तु मूले सरलतया सर्वं, नाम संक्षेपेण सर्वं सरलतया अवगन्तुं शक्यते। द्विपर्यन्तानामेव वेष्टिः इत्यस्य तु अपेक्षा अस्ति त्वम् इत्यत्र तकारस्य सकारः न भवतु, अतः तत्र द्विपर्यन्तानामेव वेष्टिः इत्यस्य अनुवर्तनं ग्राह्यं स्वीकर्तव्यम्। तकारस्य सकारादेशः तु अतित्वम् इत्यादिषु गौणे चारितार्थ्यं भजते, परन्तु तत्र अपि यदि तकारोच्चारणसामर्थ्यात् सत्त्वं निवृत्तं, तकारोच्चारणसामर्थ्यात् नेति वाच्यं, कुतः? अतित्वम् इति गौणे चरितार्थत्वात्, नाम तकारोच्चारणसामर्थ्यं, तकारोच्चारणं यद् वर्तते तस्य तु गौणे चारितार्थ्यं वर्तते, एवं खलु? गौणे चारितार्थ्यं वर्तते यदि, तर्हि अतित्वम् इत्यत्र तकारस्य सकारः न भवति त्वम् इत्यत्र, अङ्गीकुर्मः, अस्तु। नाम तस्य प्रयोजनं त्वम् इत्यत्र नास्ति, गौणे अस्ति। त्वम् इत्यत्र तु रक्षणाय अस्माभिः द्विपर्यन्तानामेव वेष्टिः इति स्वीकर्तव्यमेव अनुवृत्त्या इति आयातं खलु। परन्तु पुनः अत्र उच्यते किल, किं यत् संज्ञोपसर्जनीभूतास्तु न सर्वादयः, अतित्वम् इत्यत्र सर्वादित्वं न भवति, अतित्यद् इत्यत्रापि सर्वादित्वं न भवति, संज्ञोपसर्जनीभूतास्तु न सर्वादयः इति कृत्वा अतित्यद् इत्यत्र तु अङ्गीकुर्मः, यतोहि तत्र उच्चारणविषयः नास्ति। नाम त्वाहौसौ इत्यनेन सम्बन्धः नास्ति, क्व? अतित्यद् इत्यत्र संज्ञा च यत्र वर्तते त्यद्, तत्रापि त्वाहौसौ इति सम्बन्धः नास्ति, अतः तत्र तु संज्ञोपसर्जनीभूतास्तु न सर्वादयः इत्यनेन एव निवृत्तिः भवति तकारस्य सकारादेशस्य, प्रथमाविभक्तेः एकवचने सुप्रत्यये परतः। परन्तु अतित्वम् इति यदुक्तं खलु, अतित्वम् इति गौणे चरितार्थत्वात्, तत्र त्वाहौसौ इत्यत्र तकारोच्चारणं चारितार्थ्यं भजते, नाम गौणे अपि तकारादेशः भवतु, एतदर्थं तत्र त्वाहौसौ इत्यत्र तकारः उक्तः। एवं खलु? अन्यथा तस्यापि गौणत्वात् तकारादेशोऽपि न स्यात्। नैव, तकारादेशस्तु तत्र अस्ति एव खलु। तकारस्य सकारादेशनिवारणाय तत्र त्वाहौसौ इत्यत्र तकारादेशः उच्यते इति खलु। तर्हि द्विपर्यन्तानाम् एव इष्टिः इत्यस्य प्रयोजनं क्व? इत्यत् त्वम् इत्यत्र तत्र तकारस्य सकारः न भवतु, एवं खलु। तत्र तकारोच्चारणस्य सामर्थ्यं नास्ति, कुतः? तस्य गौणत्वे चारितार्थ्यं वर्तते, गौणत्वे अपि तत्र सत्त्वं प्राप्तमासीत्, ततः अपि निवारणाय तकारोच्चारणं तत्र चरितार्थं भवति इति। यत्तु संज्ञोपसर्जनीभूतास्तु न सर्वादयः इत्युक्तं, तस्य तु यत्र त्वाहौसौ इत्यस्य प्रसङ्गः नास्ति, अत एव भिन्नम् उदाहरणं दत्तं खलु अग्रे। किं संज्ञायां गौणत्वे च असत्त्वे न किं न, नाम त्यद् इत्यत्र सत्त्वं न
अत्वसत्त्वे नाम अत्वं सत्त्वं च न भवति संज्ञायां गौणत्वे च अत्वसत्त्वे न अत्वमपि न भवति सत्त्वमपि न भवति। अतः एवं रीत्या अत्र द्विपर्यन्तानामेवेष्टि इत्यस्य अनुवृत्तेः प्रयोजनं त्वाहौसौ इत्यत्र तकारोच्चारणस्य प्रयोजनं संज्ञोपसर्जनीभूतासनसर्वादयः इति च यदुक्तं तस्य वचनस्य च प्रयोजनं भिन्नभिन्नस्थले भिन्नभिन्नेषु उदाहरणेषु अस्माभिः अवगन्तव्यं सम्यक् इत्यर्थः। पश्यन्तु अत्र इतोपि चिन्तनात् पुनः पुनः चिन्तनं विधाय एव अयं विचारः बुद्धौ प्रविशेत्। तावान् क्लेशः नास्ति, परन्तु द्वित्राः विचाराः युगपत् बुद्धौ अत्र स्थापनीयाः भवन्ति एव यदि अत्रत्याः इमाः द्वित्राः पङ्क्तयः अवगन्तव्याः तर्हि। समीचीनं। ततः अग्रे उच्यते य इति मूले पश्यन्तु यः यौ ये इति उक्तं खलु तद्विषये कथयति। यद् शब्दस्य त्यदार्ज्यत्वे यद् सु त्यदादिनामः य असु पररूपत्वे य सु द्वयोः अकारयोः पररूपं भवति य सु सर्वशब्दवद् रूपाणि सर्वशब्दस्य यथा रूपाणि भवन्ति तद्वद् अत्रापि रूपाणि भवन्ति। यः यौ ये द्वितीय अग्रे कथयति तकाराभावान् न सत्त्वं नाम यच्छब्दे तकारः एव नास्ति तर्हि तस्य सत्त्वमपि कुतः अर्थात् न भवति एवं किल। अतः यः यौ ये यं यौ यान् येन याभ्यां यैः यस्मै याभ्यां येभ्यः यस्मात् याभ्यां येभ्यः यस्य ययोः येषां सर्वत्र सर्वनामकार्याणि यथा पूर्वम् अवगन्तव्यानि यस्मिन् ययोः येषु एवं यद् शब्दः दकारान्तः तस्यापि रूपाणि उक्तानि। तत्र त्यद् तद् एतत् एतस्य रूपाणि सम्यक्तया बुद्धौ सन्ति चेत् अस्यापि अवगमने तत्र आयासः एव नास्ति। अग्रिमः दकारान्तः शब्दः तत्रैव त्यदादिगणे पठ्यते एतद् इति तद्विषये कथयति। एष इति मूले उक्तं खलु एषः एतौ एते कथयति। एतद् शब्दस्य त्यदाद्यत्वे नाम एतद् एतस्मात् सुप्रत्ययः आदौ भवति विभक्तिः परतः आगच्छति त्यदाद्यत्वे एतद् एत एत असु पररूपत्वे एतसु सर्ववदेव रूपाणि नाम सर्वशब्दवदेव रूपाणि भवन्ति कथयति। सौ तु तकारस्य सत्त्वमिति विशेषः। सुप्रत्ययः यदा परतः भवति तदा तकारस्य स्थाने सत्त्वं भवति। का स्थितिः जायते एषसु एषसु इत्यवस्थायाम् आदेशप्रत्यययोः इत्यनेन सूत्रेण सकारस्य षत्वं भवति एषसु। सस्य ऋत्वविसर्गे सति एषः एतौ एते सम्यक्। सत्त्वं तु सौ परतः एव भवति अतः तत्र द्विवचने तु तकारस्य श्रवणं भवत्येव। द्वितीया एतम् एतौ एतान् तृतीया एतेन एताभ्याम् एतैः चतुर्थी एतस्मै एताभ्याम् एतैः एतेभ्यः पञ्चमी एतस्मात् एताभ्याम् एतेभ्यः षष्ठी एतस्य एतयोः एतेषां सप्तमी एतस्मिन् एतयोः एतेषु एवं रीत्या रूपाणि भवन्ति। सम्यक् भवन्तः स्मरेयुः सत्यः एव अस्माभिः अस्मिन्नेव प्रकरणे
तत्र अन्वादेशविषये एनादेशः अन्वादेशे गम्यमाने एनादेशः पठितः अशादेशः अन्वादेशश्च इदमो अन्वादेशेषनुदात्तस्तृतीयादौ एतदस्त्रतसोस्त्रतसौ इति तद्धितेषु पठिष्यते परन्तु अनुवृत्त्यर्थं तत्र पूर्वं स्मृतं तत्सूत्रं ततः तत्र द्वितीया टौ स्वेनः द्वितीया अम् औट् शस् इत्यर्थः टा तृतीयविभक्तेः एकवचनम् ओस् षष्ठी द्विवचनं सप्तमी द्विवचनं च तत्र एन इति आदेशः भवति एतद् शब्दस्य स्थाने कथयति अन्वादेशे द्विती मूले पश्यन्तु अन्वादेशे तु एनम् एनौ एनाम् एनेन एनयोः एनयोः कथयति द्वितीया टौ स्वेनः इत्यस्य एतद् शब्देऽपि प्रवृत्तेरिति भावः तत्र तु समस्या एव नास्ति साक्षात् समग्रस्य एतद् इति शब्दस्य स्थाने एन इति आदेशः भवति परन्तु अन्वादेशः गम्यमानः स्यात् किञ्चित् कार्यं विधातुम् उपात्तस्य कार्यान्तरं विधातुं पुनरुपादानम् अन्वादेशः इति खलु उक्तं तत्र अतः सः अन्वादेशः अत्र स्मर्तव्यः तादृशः अन्वादेशः विवक्षितश्चेत् तत्र एतद् इत्यस्य स्थाने एनादेशः कर्तव्यः अतः द्वितीयायां टायाम् ओसि च परतः एव सः आदेशः भवति अतः तत्र एनम् एनौ एनान् इति द्वितीयायाम् एनेन इति टायाम् एनयोः इति च ओसि अर्थात् षष्ठी द्विवचने सप्तमी द्विवचने च इमानि रूपाणि क्रमशः इमानि अपि लभ्यन्ते इति सम्यक् एवञ्च त्यद् तद् यद् एतद् एतान् चतुरः दकारान्तान् शब्दान् व्याख्याय अधुना अन्ये दकारान्ताः ये शब्दाः दृश्यमानाः वर्तन्ते सर्वादिगणे तेषां कः विशेषः तत्र विशेषं कथयन् अग्रे गच्छति ग्रन्थकारः तत्र व्याख्याता कथयति अथ युष्मदस्मदोः प्रक्रियां दर्शयति युष्मच्छब्दः दकारान्तः वयं जानीमः सर्वादिगणे पठ्यते अस्मच्छब्दोऽपि दकारान्तः वयं जानीमः सर्वादिगणे पठ्यते तत्र प्रक्रियां दर्शयति नाम तत्र प्रक्रिया कथं स्यात् इति प्रदर्शयति कथं प्रक्रिया वर्तते प्रथमयो नाम तत्र सूत्रं वर्तते आदौ तत्र युष्मदशब्दात् सुप्रत्ययः भवति तत्र विशेषः अस्ति सूत्रमग्रे उच्यते ङे प्रथमयोरम् इति सूत्रस्य विभक्तिपरिचयः प्राप्तव्यः सूत्रे ङे इति प्रथमं पदं भवति प्रथमयोः इति द्वितीयं पदं भवति अम् इति तृतीयं पदं भवति ङे इति लुप्तषष्ठीकं पदं भवति कथयिष्यते व्याख्यात्रापि अग्रे नाम अत्र षष्ठी विभक्तिः भवति अर्थात् ङेः इति अस्ति वस्तुतः परन्तु षष्ठ्याः श्रवणं न भवति तस्याः सौत्रत्वात् लुक् अस्ति अथवा छन्दोवत् सूत्राणि भवति इति न्यायं पुरस्कृत्य तत्र सुपां सुलुक् पूर्वसवर्णाच्छे हडाढ्यः अजारः इत्यनेन विभक्तेः लुक् सुपः लुक् अवगन्तव्यः षष्ठी अस्ति अत्र प्रथमयोः प्रथमा च प्रथमे तयोः प्रथमयोः अत्रापि षष्ठी विभक्तिः एव वर्तते द्विवचनं वर्तते प्रथमा इति शब्दस्य
अम् इति प्रथमान्तं भवति, प्रथमाविभक्तेः एकवचनान्तं भवति। आहत्य सूत्रे 3 पदानि भवन्ति। व्याख्याता कथयति युष्मदस्मद्भ्यां ङसोष् इत्यतः युष्मदस्मद्भ्याम् इत्यनुवर्तते। एवं खलु। विशेषेण अत्रत्यः सूत्रक्रमः अस्माभिः बुद्धौ स्थापनीयः। यतोहि अत्रत्यः सूत्रक्रमः सूक्ष्मतया बुद्धौ यदा भवति तदा अग्रे ये महान्तः विचाराः अस्माभिः अत्र कर्तव्याः वर्तन्ते तेषाम् अपि अस्माकं स्पष्टता भविष्यति। यद्यपि तत्र सर्वत्र एव उच्यते यत् अष्टाध्याय्याः क्रमं पुरस्कृत्य एव कौमुद्याः अवगमनं भवति इति। साक्षात् इतः प्राक्तनमेव सूत्रं भवति किं युष्मदस्मद्भ्यां ङसोष् इति। तर्हि तत्र नाम युष्मदस्मदोः रूपसिद्ध्यर्थं सप्तमाध्यायस्य प्रथमपादस्य केषाञ्चन सूत्राणां प्रयोगः भविष्यति, केषाञ्चन द्वितीयपादस्य च सूत्राणां प्रयोगः भविष्यति। तद् अनुपदमेव स्फुटीभविष्यति। तर्हि किमनुवृत्तं युष्मदस्मद्भ्याम् इत्यनुवृत्तं। कथयति अध्याहर्तव्यः नाम पञ्चमी अस्ति तत्र अनुवृत्तं यत्पदं तत्र पञ्चमी विभक्तिः वर्तते। पञ्चमी अस्ति इति कृत्वा तत्र तस्मादित्युत्तरस्य इति परिभाषा उपतिष्ठते। परस्य इति तत्र अर्थः लभ्यते। कथयति ङे इति लुप्तषष्ठीकं पृथक् पदं तदुक्तमेव। अग्रे कथयति प्रथमयोः इति प्रथमा द्वितीया विभक्त्योः लाक्षणिकम् इति भाष्यम्। नाम भाष्ये अत्र प्रथमयोः इति पदेन प्रथमा विभक्तिः द्वितीया विभक्तिः च विवक्ष्यते इति। प्रथमा विभक्तिः नाम सु औजस् अम् औक्षस्। अतः एव त्वं युवां यूयं त्वं युवां युष्मान् आधिक्येन विभक्तेः अन्ते अम् इत्येव श्रूयते। द्वितीया बहुवचने निषेधः वक्ष्यते शसो न साक्षात् अग्रिममेव सूत्रं, परन्तु प्रकृते तु अम् इत्येव विशेषः भवति। अस्तु तर्हि ङे चतुर्थी विभक्तेः एकवचनम् अस्ति। तुभ्यं मह्यं तत्रापि अम् श्रूयते अन्ते। अस्तु किं कथयति तदाह युष्मदस्मद्भ्याम् इत्यादिना नाम सूत्रार्थः कः अस्ति सः पठनीयः। तर्हि अनुवृत्त्यादिकम् अपि सर्वं ज्ञातं, सूत्रार्थः अत्र कथं सम्भवति कः भवति इति पश्यामः अधुना। कथयति युष्मदस्मद्भ्यां परस्य ङे इत्येतस्य युष्मदित्येतस्मात् अस्मदित्येतस्मात् च परतः यः ङे वर्तते तस्य प्रथमा द्वितीययोः च अमादेशः स्यात्। नाम युष्मत् शब्दात् परतः अथवा अस्मत् शब्दात् परतः ङे इति अस्ति चतुर्थी विभक्तेः एकवचनं, तस्य स्थाने अम् इति आदेशः भवति। प्रथमा विभक्तिः अस्ति अथवा द्वितीया विभक्तिः अस्ति अर्थात् सुऔजस् अमौक्षस् इति वा वर्तते। कस्मात् युष्मत् शब्दात् अथवा अस्मत् शब्दात्, तर्हि तस्य स्थाने अपि अम् इति आदेशः भवति। एवं खलु। अग्रे उच्यते सोरमादेशे कृते न विभक्तौ इति मस्य नेत्वम्। नाम युष्मद् सु इति भवति स्थितिः। तत्र सु इत्यस्य स्थाने यतोहि प्रथमाविभक्तेः विषयः वर्तते, प्रथमाविभक्तौ सु इति प्रत्ययोऽपि अन्तर्भवति। अम् इति आदेशः भवति, अतः सु इत्यस्य विभक्तित्वं यद् वर्तते तद् स्थानिवद्भावेन अमादेशेऽपि वर्तते एव।
अतः तत्र अम् इत्यस्य यः मकारः तस्य मकारस्य इति संज्ञा न भवति। कुतः? न विभक्तौ तु स्मः इत्यनेन। कथयति युष्मद् अम् अस्मद् अम् इति स्थितं। युगपत् द्वयोः रूपसिद्धिः विचारः क्रियमाणः वर्तते। युष्मच्छब्दः अस्मच्छब्दः च युगपत् स्वीक्रियमाणः वर्तते, यतोहि प्रक्रियायां महत्साम्यं वर्तते। अतः समीचीनं। युष्मद् अम् अस्मद् अम् इति स्थितं नाम इति एतावान् तत्र एतावती स्थितिः प्राप्यते ङे प्रथमयोरम् इति सूत्रस्य प्रवृत्त्याः परम्। कथयति अग्रे अधिकृत्य इति नाम अधिकारसूत्रं वर्तते। किं तद् सूत्रमुच्यते? मपर्यन्तस्य इति। अयम् अधिकारः वर्तते। पश्यन्तु, इदानीं सप्तमाध्यायस्य द्वितीयपादस्य तत्र 91तमं सूत्रम् इदं भवति। एवं किल? तत्र कथयति नाम अस्य सूत्रस्य पदपरिचयं प्राप्नुमः। मः पर्यन्तं नाम अवधिः, यस्य सः मपर्यन्तः तस्य मपर्यन्तस्य, एवं रीत्या अत्र विग्रहः कर्तुं शक्यते। मूले उक्तम् इत्यधिकृत्य नाम अधिकारसूत्रमिदं भवति। वा न वा? कथयति कार्याणि वक्ष्यन्ते इति शेषः। तत्र काशिकायाम् उच्यते मपर्यन्तस्य इत्ययम् अधिकारः यदितः ऊर्ध्वम् अनुक्रमिष्यामः मपर्यन्तस्य इत्येवं तद्वेदितव्यम् इति। इतः अनन्तरं ये केचन विधयः वक्ष्यन्ते युष्मत् शब्दसन्दर्भे अस्मत् शब्दसन्दर्भे वा, तत्र मपर्यन्तस्य कार्यं भविष्यति। अत्र चापि यानि सूत्राणि भवन्ति अथवा यः सूत्रक्रमः भवति सः अस्माभिः बुद्धौ स्थापनीयः। अष्टाध्यायीं पुरतः संस्थाप्य वा अथवा कण्ठस्थीकृतानां सूत्राणां पुनः बुद्धौ स्मरणं कृत्वा। यतोहि सूत्रेषु अत्र बाध्यबाधकभावः अपि अग्रे चर्चनीयः वर्तते अपेक्षितानाम् इष्टानां च रूपाणां सिद्ध्यर्थम्। कार्याणि वक्ष्यन्ते इति शेषः। तानि कार्याणि तु अनुपदमेव वक्ष्यन्ते। तत्र एकं कार्यम् अधुना उच्यमानमेव वर्तते अग्रे। तद् किं? त्वा हौ सौ स्थितिः का अस्ति? युष्मदम् अस्मदम् कस्य सूत्रस्य प्रवृत्तेः अनन्तरं? ङे प्रथमयोरम् इति सूत्रस्य प्रवृत्तेः अनन्तरम्। एवं खलु? तर्हि तत्र सूत्रं भवति त्वा हौ सौ इति। तत्र उच्यते त्वश्च अहश्च त्वाहौ विग्रहः कर्तव्यः। त्वाहौ इति प्रथमाविभक्तेः द्विवचनान्तं रूपं भवति। सम्यक्। सौ इति सप्तम्यन्तं भवति। सप्तमीविभक्तेः एकवचनान्तं भवति। विभक्तिनिर्देशमात्रम् अत्र पठितं वर्तते। अस्य अन्यः सर्वोऽपि सूत्रार्थः कथं भवति, के च अत्र विचाराः सन्ति, तान् सर्वान् अपि विषयान् वयम् अग्रिमे पाठे पठिष्यामः। अपि च युष्मत् शब्दस्य अस्मत् शब्दस्य च सर्वेषां रूपाणां सिद्धिं करिष्यामः। काचित् अत्रापि दीर्घा यात्रा कर्तव्या भविष्यति। अस्तु। मुनित्रयं नमस्कृत्य लुप्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। एवञ्च हलन्तपुंलिङ्गप्रकरणस्यास्य अस्माकं क्रमे तत्र अयं 39 पाठः अथवा
चत्वारिंशत्तमः पाठः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः। चत्वारिंशत्तमः न ऊनचत्वारिंशत्तमः क्षन्तव्यः।